रंजू रंजुलता चरणदासस्य नागसमत्र धर्मार्थ काममख्यः चतुर्वर्गतमः शैराहुगत तृतीयार्थ पूजा परमाह संकल्पं करिष्य ओम माता से कुसमस्या ये अल्लाह मल्ला हरि परमयम आयस भायस रोहितनम सर्वमंगलमंगल्य वरण वरदम सर्वनारायण नमस्कृत्य सर्वं पुराणानि कामेतम नारायण परमतम भीमतार्थं श्रीलक्ष्मीमन्दिरं सुरासय सर्वविघ्न विनाशय प्रभुमराधीपतयः। भगवान हिरण्यगर्भ्यो नमः लक्ष्मी नारायणभ्यो नमः गुणामणि सहस्र नमः हरिपंतरभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः सायुधभ्यो पंचगणपत्यादि पंचगणपतिभ्यो नमः भूरासे भूरस्य देवस्य विश्वाय विश्वास्य भगवस्य धत्रे प्रचोदयस्य प्रचोदयस्य ज्ञानस्य दुर्योधन दुर्योधनापदे दुर्योधनापदे अतिप्रापसमहतसत्रयः पुनर्जन्मससारः दुर्जन्मधारमपयसुतकुमारः वरविचित्रत्रयगुणस्य तम्बरमस्य वरुणस्य समहजनित्यं वरुणस्य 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 वरुणमासिनः वरुणस्य वरुणमासिनः वरुणाय नमः पुण्याय वरुणमसनाय उग्रमाय च विघ्नतजाः अभिगतजनमस्य धनुर्भुजा अत्र भटविधगणपत्यादि पंचदवत भीमत पत्रोणार्पित नैवेद्यम स्वाहा। गुरुनमस्वात्र भटविधगणपत्यादि पंचदवत भीमत पत्रोणार्पित नैवेद्यम स्वाहा। गुरुनाया स्वाहाया स्वाहाया स्वाहा गुरुनाया स्वाहा समर्पयामि नमः। ओम ध्यान पुस्तकले समर्पयामि नमः। ओम नमः गंगे गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलस्मिन् सनद गुरु गुरु क्षेत्रमय अमंगः यतर्म प्रणति धान नमः विष्णु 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 शुक्लम धर्म विष्णु सचिवर्ण चतुर्भुजा प्रसन्न पत्रम धाई सर्व विघ्न प्रसन्न सकल कल्याण भाजम तत्र पुरुषोत्तम नित्य गुलाम शरण।